తడిల్లే గాధన్మీం తవరసశివైస్వానరమీం నిషణ్ణా అప్యుపరి కమలాం తమకలాం మహాబద్మానవ్యామలమాయ మనస మకాంతా పశ్యందో తదది పరమానందలహ పరమాహ్లాదల పరమాహ్లాదల భవాని తం దాసే మయి వితరదృష్టిం సకరుణ విధి స్తో వాతయవామి భవాని తమిది తదే తం దస్మే దిశ సాయజ్య పదవీ బుకొంద బ్రహ్మేంద్ర స్ఫుటమకీరాజిత పదం తృవామ బరితృప్తేన మనస శరీరార్త శంభోరవరంఖ్య ఘతమూ ఎత్తం సకల మరుణ వందం కుశానమ్రం కుభ్యానమ్రం కలసూటాగుట

त्रयाणां देवानां त्रिगुणजनिजानां दवशिवे भवेद्बोजा बोजा तव चरणयो विरचिता तदा हि त्वत्पादोत्फकनमणिपीठस्य निकटे चिदाह्येदे सस्त्वङ्गुलित शश्व कुलित कुरो स्थिरा स्थिरा हेदेशस्त्व स्मगुलित स्मगुलितं करोतं समकुड विरिञ्जके पञ्चत्वं रजति हरिरात्मो विरधिं विनासं हि नाशो भजति धनधनदो देयाधिधनं विदन्द्रि माहेन्द्रिविदधिर्विसम्मिलितत्र सा महासंहारे अस्मिन् विकर्ति सति त्वत्प्रतिरसो

ક્રિબોટ તપાસ સુધાભ્યાસ પાઠ્યા પ્રતિભય જરા મૃતિ હરણી વિભત્તિ करालं यक्वेलं कबलितवतः कब कालगलन न सम्बोधन्मोलं तव जनिनी ताडङ्कमहिमा किरीडं वैरिञ्चं बरिहरपुरखकैडबित कठोरे कोडीरे स्थलसिजगिजम्भारिमगुडं प्रणन्देष्वेतेषु प्रसवमुभयादस्त्यभवनं भवस्याभिुक्ताने तव परिजनोक्तिर्विजयते स्वदेहोद्बोधाृणिविरणिरमात्याभिरविदो निषेवे नित्ये त्वामहमधि सदा भावयधिया हिवाश्चर्यं दस्यातृणेन समृद्धिं दृणयतो सभासंवर्तात्मेन विरचयतिरिराजनविधिं सशुश्चत्यातन्त्रैः सकलमधिसन्ताय भुवनम्

शक्तिकामः क्षितिरद्रविः सीदकिरणः स्मरोऽहंषक्रस्तदनु च परामारहरः अमी कुल्ले गाविति स्त्रीभिरवसानेषु गणितं भजन् देवर्नास्ते तपजन्निनामवयो स्मरं योनीं लक्ष्मीं त्रिधयमदमादौ धवमनो जाये नित्यै निरुवधि महाभोगरसिका बदन्दि त्वां चिन्दामणि गुणनिभतार्चवदया शिवागुणोजो पन्तका सुरभहृद सुरभिहृदय धारा हृदि सुतैः सतैः